नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नार। गृहराज्यमन्त्री नित्यानंद रायः ह्यः लोकसभायां जन्म मृत्यु पंजीकरण विधेयकं 2026 प्रस्तावयत्। विधेयकोऽयं नवषष्ट्युत्तरनवदशतमवर्षस्य नियमस्य संशोधनं कर्तुम् ईहते। विधेयके नियमः विहितः यत् यदि कस्यचित् जन्मनः मरणस्य वा सूचना एकवर्षात् परं दीयते तर्हि कार्यपालक दण्डाधिकारी तस्य अनुमतिं दास्यति। वर्षद्वयात् परं तु प्रथमश्रेणी न्यायिक दण्डाधिकारिणः आदेशेन एव पञ्जीकरणं भविष्यति। केन्द्रीय संसदीय कार्यमंत्री किरेन रिजिजू ह्यः प्राहिणोत् यत् सार्वजनिक परीक्षा संशोधन विधेयकम् अधिकृत्य चर्चाकाले कांग्रेस सदस्याः विधेयकम् अधिकृत्य किमपि न उक्तवन्तः, अपि तु असम्बद्धान् राजनैतिक विषयान् एव समुत्थापितवन्तः। सः अवोचत् यत् एतत् संशोधनं छात्राणां चिन्ताः अङ्गीकृत्य तेषामेव मांगम् अधिकृत्य आनीतम् अस्ति। मन्त्री सप्रमाणं प्रोक्तवान् यत् प्रधानमन्त्रिणः एतेन विधेयकानयन निर्णयेन परीक्षा प्रणाल्यां प्रति छात्राणां विश्वासः पुनः सुदृढीभूतो वर्तते। केन्द्रीय गृहमन्त्री अमित शाहः असमस्य मुख्यमन्त्रिणा डॉक्टर हेमंत बिस्वा शर्मा इत्यमुना सह वार्तालापं विधाय ऊर्ध्वा असम क्षेत्रे प्रवृत्तस्य विनाशकारी जलौघस्य पश्चात् प्रचलन्त्याः आपदुद्धरण व्यवस्थायाः समीक्षाम् अकरोत्। सामाजिक सञ्चारपटले मुख्यमन्त्री डॉक्टर शर्मा न्यवेदयत् यत् अमित शाहः स्थितेः विषये पृष्टवान्। सहैव आश्वस्तवान् यत् भारत सर्वकारः जलौघ प्रभावितेषु क्षेत्रेषु पुनर्निर्माण कार्यार्थम् आवश्यकं साहाय्यं प्रदास्यति। मुख्यमन्त्रिणा प्रोक्तं यत् संकटकाले केन्द्रीय सर्वकारस्य सर्वाणि अभिकरणानि संसधानि च असम जनतायाः सेवायां सन्नद्धानि सन्ति इति गृहमन्त्री प्रख्यापयत्। होर्मुज् जलसन्धौ अनेकेषु समुद्रीय नौकायानेषु सद्यः एव कृतानाम् आक्रमणानां भारतं दृढतया निन्दाम् अकरोत्। अस्मिन् क्षेत्रे वाणिज्यिक नौवहनस्य नागरिक मूलसौकर्याणां च लक्ष्यीकरणं समाप्तं भवेत् इति उक्तवान्। संयुक्तराष्ट्रसङ्घस्य भारतस्य स्थायी प्रतिनिधिः पर्वतनेनि हरीशः अवदत् यत् अस्मिन् क्षेत्रे वर्तमानस्य संघर्षस्य अल्पकालस्य विरामानन्तरम् आक्रमणानि पुनरारम्भितानि, शत्रुतायाः वृद्धिः च अभवत्। सः अवदत् यत् अन्ताराष्ट्रिय जलमार्गैः स्वतन्त्रं निर्बाध्यं च नौचालनं वाणिज्यं च पुनः स्थापनीयम्। झारखंड राज्यस्य कतिपय सांसदं समेत्य अनेके भारतीय जनता दलस्य सांसदाः ह्यः झारखंड लोकसेवा आयोगस्य परीक्षायाः अनुमानितं प्रश्नपत्र गौप्यता भंग प्रकरणम् अधिकृत्य संसदि उग्रविरोधं प्रदर्शनं व्यधुः। सांसदाः अस्मिन् प्रकरणे सीबीआई संस्थया अन्वेषणस्य याचनां कुर्वन्तः झारखंड मुख्यमन्त्रिणः हेमंत सोरेन इत्यस्य त्यागपत्रम् अयाचन्त। सर्वोच्च न्यायालयेन ह्यः कृष्णांगारक आवंटन प्रकरणे पूर्व प्रधानमन्त्रिणं डॉक्टर मनमोहन सिंहं विरुध्य जायमानम् आपराधिक अभियोगं समापितम्। अनेनैव सह तस्य विरुद्धं निस्सारितः आह्वानादेशः अपि निरस्तीकृतः। ओडिशा राज्यं तावत् जलौघस्य आपत्कालिस्थित्या सन्तप्यते। उच्चवस्थितानां नदीनां प्रवाहेण विशाल भूभागः जलमग्नायते। येन सहस्रशः जनाः विस्थापिताः अभवन्। अनेकेषु मण्डलेषु च जनजीवनम् अस्तव्यस्तं सञ्जातम्। पाकिस्तान अधिकृत्य जम्मू कश्मीर प्रदेशे वर्धमान अशान्तेः मध्ये पाकिस्तानी सैनिकैः कृतस्य क्रूरदमनस्य समये गतदिनद्वयोः न्यूनातिन्यूनं 40 जनाः मृताः, बहवः जनाः व्रणिताः च अभवन्। प्रतिवेदनानि उद्धृत्य यूनाइटेड कश्मीर पीपल्स नेशनल पार्टी इत्यनेन बुधवासरे आरोपितं यत्
रावलकोट मीरपुर इत्यादिषु क्षेत्रेषु जुलै 27तः 28 पर्यन्तं प्रायः 40 नागरिकाः मारिताः, अन्ये च नैके व्रणिताः, केचन कारणं विनैव निगडिताः इति वार्ताः। धन्यवादाः।